सर्वमङ्गलमङ्गल्ये सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्ववरदे सर्वदुष्टाभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी बुद्धिमुक्तिप्रदायिनी मन्त्रमुग्धे सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरविद्ये देवी आदिशक्ति महेश्वरी योगस्मे योगसम्भूते महालक्ष्मी नमोऽस्तुते। स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोऽस्तुते। श्वेताम्बरधरे देवी ज्ञानालङ्कारभूषिते जलस्थिते जगन्माता महालक्ष्मी नमोऽस्तुते। महालक्ष्मी अष्टकस्तोत्रं यत्पठे भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले परे नित्यं महापापविनाशनं त्रिकालं परे नित्यं धनधान्यसमन्वितात् आयतनवान् भवति एवं वेद यो समामं प्रतिष्ठां वेद तदेव तिष्ठति। राजाय प्रसन्नसाहिने नमो वयं वै स्वरणाय कुर्महे कामान् कामकामाय मह्यं कामेश्वरो वै स्वरणो ददातु। कुबेराय वैश्रवणाय महाराजाय नमः। आयतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्निरायतनं वेद आयतनवान् भवति आवो वा अग्निरायतनम् आयतनवान् भवति य एवं वेद योगामायतनं वेद आयतनवान् भवति। वायुर्वा अपामायतनम् आयतनवान् भवति यो वायुरायतनं वेद आयतनवान् भवति। आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योगामायतनं वेद आयतनवान् भवति। असो वै तदन्नवामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति। आवो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति। आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति। आवो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति। नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति। आवो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति। आयतनं वेद आयतनवान् भवति
போற்றி. ஓம் ஸ்ரீ சிவசங்கரியே போற்றி. ஓம் ஸ்ரீ விஷ்ணு பத்மினியை போற்றி. ஓம் ஸ்ரீ பிரம்மசக்தியே போற்றி.